ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कन्ध अथैकोनत्रिंशोऽध्यायः। पुरञ्जन उपाख्यानर तात्पर्य। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। प्राचीनबर्हिरुवाच भगवंस्ते वचोऽस्माभिर्न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्ममोहिताः। नारद उवाच पुरुषं पुरञ्जनं विद्यात् यद्विनक्तात्मनः पुरम् एकदुत्रिचतुष्पादं बहुपादम् अपादकम्। यो विज्ञाता हृतस्तस्य पुरुषस्य सखेश्वर जन्म विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः। यदा जिघृक्षन् पुरुषः कात्स्येन प्रकृतेर्गुणान् नवद्वारं द्विहस्ताघ्रिं तत्रामनुतसा द्वितीः। बुद्धिं तु प्रमदा विद्यान् ममाहमिति यत्कृतं जाम् अधिष्ठाय देहस्मिन् पुमान् भुङ्क्ते अक्षभिर्गुणान्। सखाय इन्द्रियगुणा ज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः। बृहद्बलं मनोविद्यात् उभयेन्द्रियनायकं पञ्चाला पञ्चविषया जन्मध्ये नवखं पुरम्। अक्षिणी नासिके हास्यम् इति पञ्चपुरःकृता दक्षिणा दक्षिणः कर्ण उत्तरा चोत्तरः स्मृतः। पश्चिमे इत्युधो द्वारौ गुदं शिश्नति विभूयोच्यते। खज्योताभिर्मुखी चात्र नेत्रे एकत्र निर्मिते रूपं बिभ्राजितं ताभ्यां विचस्ते चक्षुषेश्वरः। नलिनी नालिनी नासे गन्धः सौरभ उच्यते। घ्राणो वधुतो मुख्यासं
विपणो वाग्रसदृश आपणो व्यवहारोऽत्र चित्रमन्धो बहुजनं पितृहुर्दक्षिणः कर्ण उत्तरो देवहुस्मृतः प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंहितं पितृजानं देवजानं श्रुताश्रुतधरात् व्रजेत् आसुरी मेढ्रं मर्भाग द्वार्भ्यो वायो ग्रामीणां रतिः उपस्थो दुर्मदः प्रोक्तो निरुतिर्बुध उच्यते वैशसं नरकं प्राप्युर्लुब्धो कोन्धौ तु मे शृणु हस्तपादौ पुमांस्ताभ्यां युक्तो जाति करोति च अन्तःपुरं च हृदयं विशुचिर्मनो उच्यते तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा तथोपद्रष्टात्मा तद्वृत्तिरनुकार्यते देहो रथस्त्रिन्द्रियास्व संवत्सरयो गतिः द्विकर्मचक्रस्त्रीर्गुणध्वजः पञ्चासु बन्धुरः मनोरश्मिर्बुद्धिसूतो रुण्डीलो द्वन्द्वकूवरः पञ्चेन्द्रियार्थप्रक्षेपः सप्तधातुवरोधकः आकुतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति एकादशेन्द्रियचमुः पञ्चसूना विनोदकृत् संवत्सरचण्डवेगः कालो येनोपलक्षितः तस्याह्नानिह गन्धर्वा गन्धर्व्यो रात्रयः श्रुताः हरन्त्याहुः परिक्रान्त्या षष्ट्युत्तरशतत्रयम् कालकन्या जरा साक्षात् लोकस्तां नाभिनन्दति स्वसारं गृहे मृत्यु क्षयाय यवनेश्वरः आधयो व्याधयस्तस्य सैनिका यवनाश्चरा भूतोपसर्गासुरयः प्रज्वारो द्विविधो ज्वरः एवं बहुविधैर्दुःखैर्दैवभूतात्मसंभवैः क्लिश्यमानः शतं वर्षं देहे देहि तमोभृतः प्राणेन्द्रियमनोधर्मान् आत्मन्यध्यस्य निर्गुणः शेते कामलवान्ध्यायन् माहम् इति कर्मकृत् यदात्मानम् अभिज्ञाय भगवन्तं परं गुरुं पुरुषस्तु विसज्जेत गुणेषु प्रकृतेः रद्रो गुणाभिमानी स तदा कर्माणि कुरुते वश शुक्लं कृष्णं लोहितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिंस्तान् लोकान्नाप्नोति कर्हिचित् दुःखोदर्कान् क्रियायांसां तमः तत्कोटात् क्वचित् पुमान् क्वचित् स्त्री क्वचितोऽनुभवमन्धति देवो मनुष्यस्त्रीजर्ग यथा वा कर्मगुणं भवः क्षुत्परितो यथा दीनः सारमेयो गृहं गृहं चरन् विन्दति यद्दृष्टं दण्डबोधनम् एव वा तथा कामाशयो जीव उच्चावच पथा भ्रमन् उपर्यधो वा मध्ये वा जातिदिष्टं प्रियाप्रियं दुःखे स्वकतुरिणापि दैवाभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चेत् प्रतिक्रिया यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्धेन साधत्ते तथा सर्वाः प्रतिक्रियाः नैकान्ततः प्रतिकारः कर्मणां कर्म केवलं द्वयं ह्यविद्यो प्रसृतं स्वप्ने स्वप्न इवानघ अर्थे ह्यविद्यमानेऽपि संश्रुतिर्न निवर्तते मनसा लिङ्गरूपेण स्वप्ने विचरतो यथा अथात्मनोऽर्थभूतस्य
जतोऽनर्थपरम्परा संस्कृतिस्तद्व्यवच्छेदो भक्त्या परमया गुरु। वासुदेवे भगवती भक्तियोग समाहित सदृचीनेन वैराग्यं ज्ञानं च जनयिष्यति। सुचिरादेव राजर्षे स्यादच्युतकथाश्रय शृण्वत श्रद्धधानस्य नित्यदा स्यादधीयतः। यत्र भागवता राजन् साधवो विशदाशया भगवद्गुणानुकथन श्रवणो व्यग्रचेतसः। तस्मिन् महन्मुखरिता मधुभिचरित्र पीयूषशेषसरित परितः स्रवन्ति ताजे पिबन्ति अभितृषो नृपगाढकर्णैः स्पृश्यन्तः सन्तृढभयो शोकमोहा। एतैरुपद्रुतो नित्यं जीवलोकस्वभावतैः न करोति हरेर्नूनं कथामृतनिधो प्रजापतिपतिः साक्षात् भगवान् गिरिशो मनु। दक्षादयः प्रजाध्यक्षा नस्तिकाः सनकादयः। मरीचिर्यत्र्यङ्गिरसो पुलश्च पुलः क्रतुः भृगुर्वसिष्ठ इत्येते मदन्ता ब्रह्मवादिनः। अद्यापि वाचस्पतयस्तपविद्या समाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरम्। शब्दब्रह्मणि दुष्पारे चरन्त उरुविस्तरि मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परम्। यदा समनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठिताम्। तस्मात् कर्मसु बर्हिष्मन् अज्ञानादर्थकाशिषु मार्थदृष्टिं कृता श्रोत्र स्पर्शिस्पष्टवस्तुषु। स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दन आहुर्ध्रुवो धियो वेदं सकर्म तद्विदः। आस्तिर्यदभै प्रागग्रैः कार्ष्येन क्षितिमण्डलं स्तब्धो बृहद्मधान्मानि कर्म न वै सृजत्परं। तत्कर्म हरितोषं यत् सा विद्या तन्मतिर्जया। हरिर्देहभृतमात्मा स्वयं प्रकृतिरीश्वर तत्पादमूलशरणं जतह्येमो नृणाम्यः। स वै प्रियतमश्चात्मा जतनो भयमन्वपि इति वेद स वै विद्वान् जो विद्वान् स गुरुर्हरिः। नारद उवाच प्रश्न एवं हि संच्छिन्नो भवतः पुरुषर्षभ अत्र मे वदतु गुह्यं निशामय सुनिश्चितं। क्षुद्रं चरं सुमनसां शरणेमि चित्वा रक्तं षडङ्घ्रि गुणसामसुलुब्धकर्णम्। अग्रे वृकान् शुत्रुपो अभिगणज्यजान्तं पृष्ठे मृगं मृगय लुब्धकबाणभिन्नम्। अस्यार्थः सुमनः सधर्मणां स्त्रीणां शरणाश्रमे पुष्पमधुगन्धवत् क्षुद्रतमं काम्यककर्मविपाकजं कामसुखलभं जयुः अस्त्यादिविचिन्नन्तं मिथुनिभूय तदभिनिवेशितमनसं षडङ्घ्रिगणसां गीतवदति मनोहर वनितादि जनालाप्येष्वित तमरोपति प्रलोभित कर्णमग्रे मृगजुधवदात्मन आयुर्हरतो होरात्रान्तान् काललवो विशेषान् अभिगणज्य गृहेषु विहरन्तं पृष्ठत एव परोक्षमनुप्रवृत्तो लुब्धकः प्रतुन्तः शरणे जमिह पराविध्यति तमिम् आत्मानं महो राजन् भिन्न हृदयं द्रष्टुमर्हसीत्।
सत्त्वं विचक्ष्य मृगते स्थितात्मनोऽन्त चित्तं निजच्छ हृदि कर्णधुनीं च चित्ते जयं घनाश्रम सप्तमजूथगाथं प्रीणहि हंसशरणं विरमक्रमेण राजोवाच श्रुतमन्वीक्षितं ब्रह्मन् भगवान् यदभाषत नैतज्जानन्त्युपाध्यायाः किं न ब्रूयुर्विदुर्यते संसूयत्रे तुमे विप्र संच्छिन्नस्तत्कृतो महान् ऋषयोऽपि हि मुह्यन्ति यत्र निन्द्रियवृत्तयः कर्मण्यारभते येन पुमानीय विहायतम् अमुत्राण्येन देहेन जुष्टानि स जदश्नुते इति वेदविदं वादः श्रूयते तत्र तत्र कर्म यत्क्रियते प्रोक्तं परोक्षं न प्रकाशते। नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयानिमं मृत्युज्य स्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशेनेतरेण वा ममैते मनसा जदसावहमिति ब्रुवन् गृह्णीयात् तत्पुमान् राद्धं कर्म येन पुनर्भवः यथानुमीयते चित्तम् उभयैरिन्द्रियैर्हितैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः नानुभूतं क्वचानेन देहेना दृष्टमश्रुतं कदाचित् उपलभ्येत यद्रूपं यादृगात्मनि तेनस्य तादृशं राज्ञं लिङ्गिनो देहसम्भवं श्रद्धत्स्वाननुभूतोऽर्थो न मनः स्रष्टुमर्हति मन एव मनुष्यस्य पूर्वरूपाणि संसति भविष्यत्यश्च भद्रं ते तथैव न भविष्यतः अदृष्टम् अश्रुतं चात्र क्वचिन्मर्मसु दृश्यते यथा तथानुमन्तव्यं देशकालक्रियाश्रयम् सर्वे क्रमानुरोधेन मनसीन्द्रियगोचरा आयन्ति वर्गशो जन्ति सर्वे समनसो जनाः सत्त्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तम् अश्चन्द्रमसिदं वेदम् उपरद्यावभासते नाहं ममेति भावोऽयं पुरुषे व्यवधीयते यावत् बुद्धिमोक्षार्थ गुणव्यूहो ह्युनादिमान् सुप्तिमूर्च्छोपतापेषु प्राणायान्नभिघातत नेहते अहम् इति ज्ञानं मृत्युप्रज्वारयोरपि गर्भे बाल्येऽप्यपौष्कल्यादेकादशविधं तदा लिङ्गं न दृश्यते यूनः कुवां चन्द्रमसो यथा अर्थे ह्यविद्यमानेऽपि संश्रुतिर्न निवर्तते ध्यायतो विषयान्नस्य स्वप्नेर्नर्थागमो यथा एवं पञ्चविधं लिङ्गं त्रिभृत्षोडशविस्तृतम् एष चेतनया युक्तो जीव इत्यभिधीयते अनेन पुरुषो देहानुपादत्ते विमुञ्चति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति यथा तृणजलौकेयं नापजात्यपजाति च न त्यजेन्द्रियमाणोऽपि प्राग्देहाभिमतिं जनः यावत् अन्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनम् यदाख्यैश्चरितान् ध्यायन् कर्मण्याचिनुते स्मृतं सति कर्मण्यविद्यायां बन्धः कर्मण्यनात्मनः यदख्यैश्चरितानां ध्यायान् कर्मण्यचिनुते सत्कृत् सति कर्मण्यविद्यायां बन्धः कर्मण्यनात्मनः
अतस्तदपवादार्थं भज सर्वात्मना हरिं पश्यंस्तदात्मकं विश्वं स्थित्युत्पत्त्यप्ययाजतः। मैत्रेय उवाच भागवतो मुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्श्य ह्यमुमामन्त्र्य सिद्धलोकं ततो गमत्। प्राचीन बर्हिराजर्षि प्रजासर्गाभिरक्षणे आदिश्य पुत्रान् अवमत्तपसे कपिलाश्रमम्। तत्रैकाग्रमना वीरो गोविन्दचरणाम्बुजं विमुक्त सङ्गोभजन् भक्त्या तत्साम्यतां गावत्। एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणा नग जः श्रीवयज्जः शृणुयात् स लिङ्गेन विमुच्यते। एतन्मुकुन्दशसा भुवनं पुनानं देवर्षिवर्ज्यमुखनिःसृतमात्मशौचं यः कीर्त्यमानम् अधिगच्छति पारमेष्ठ्यं। नास्मिन् भवे भ्रमति मुक्त समस्तबन्ध अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम्। एवं स्त्रियाश्रमः पुंस छिन्नोमुत्र च संशयः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्राचीनबर्हिनारदसंवादो नाम 39 भीमस्यापि रणे भङ्गो मुनेः अपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।